श्रीरामचन्द्र स्तुतिः। नमामि भक्तवत्सलं कृपालुशीलकोमलं भजामि ते पदाम्बुजं ह्यकामिनां स्वधामदो निकामश्यामसुन्दरं भवाम्भुवार्धिमन्दरं प्रफुल्लकञ्जलोचनं मदादिदोषमोचनम् प्रलम्बबाहुविक्रमं प्रभो प्रमेयवैभवं निसङ्गचापसायकं धरं त्रिलोकनायकं दिनेशवंशमण्डनं महेशचापखण्डनं मुनीन्द्रचित्तरञ्जनं सुरारिवृन्दभञ्जनं मनोजवैरिवन्दितं यजादिदेवसेवितं विशोधबोधविग्रहं समस्तदूषणापहं नमामि जानकीपतिं सुखाकरं सतां गतिं भजे सशक्तिसानुजं सचीपतिप्रियनुजं। त्वदङ्घ्रिसीमये नरा भजन्ति हीनमत्सराः पतन्ति नो भवार्णवे वितर्कवीचिसङ्कुले विविक्तवासिनः सदा भजन्ति मुक्तये मुदा निरसहीन्द्रियादिकं प्रयान्ति ते गतिं स्वकम्। त्वमेकमद्भुतं प्रभुं निरीहमीश्वरं विभुं जगद्गुरुं च शाश्वतं तुरीयमेव केवलं भजामि भाववल्लभं सुयोगिनां सुदुर्लभं स्वभक्तकल्पपादपं समस्तसेव्यमन्वहम्। अनूपरूपभूपतिं नतोऽहमुर्विजापतिं प्रसीद मे नमामि ते पदाब्जभक्ति देहि मे। पठन्ति ये स्तवं त्विदं सदादरेण ते पदं व्रजन्ति नात्र संशयं त्वदीयभक्तिसंयुताः। इति श्रीरामचन्द्र स्तुतिः। श्रीरामचन्द्र स्तुतिः। नमामि भक्तवत्सलं कृपालुशीलकोमलं भजामि ते पदाम्बुजं ह्यकामिनां स्वधामदो निकामश्यामसुन्दरं भवाम्भुवार्धिमन्दरं प्रफुल्लकञ्जलोचनं मदादिदोषमोचनम् प्रलम्बबाहुविक्रमं प्रभो प्रमेयवैभवं निसङ्गचापसायकं धरं त्रिलोकनायकं दिनेशवंशमण्डनं महेशचापखण्डनं मुनीन्द्रचित्तरञ्जनं सुरारिवृन्दभञ्जनं मनोजवैरिवन्दितं यजादिदेवसेवितं विशोधबोधविग्रहं समस्तदूषणापहं नमामि जानकीपतिं सुखाकरं सतां गतिं भजे सशक्तिसानुजं सचीपतिप्रियनुजं। त्वदङ्घ्रिसीमये नरा भजन्ति हीनमत्सराः पतन्ति नो भवार्णवे वितर्कवीचिसङ्कुले विविक्तवासिनः सदा भजन्ति मुक्तये मुदा निरसहीन्द्रियादिकं प्रयान्ति ते गतिं स्वकम्। त्वमेकमद्भुतं प्रभुं निरीहमीश्वरं विभुं जगद्गुरुं च शाश्वतं तुरीयमेव केवलं भजामि भाववल्लभं सुयोगिनां सुदुर्लभं स्वभक्तकल्पपादपं समस्तसेव्यमन्वहम्। अनूपरूपभूपतिं नतोऽहमुर्विजापतिं प्रसीद मे नमामि ते पदाब्जभक्ति देहि मे। पठन्ति ये स्तवं त्विदं सदादरेण ते पदं व्रजन्ति नात्र संशयं त्वदीयभक्तिसंयुताः। इति श्रीरामचन्द्र स्तुतिः। श्रीरामचन्द्र स्तुतिः। नमामि भक्तवत्सलं कृपालुशीलकोमलं। भजामि ते पदाम्बुजं ह्यकामिनां स्वधामदो निकामश्यामसुन्दरं भवाम्भुवार्धिमन्दरं प्रफुल्लकञ्जलोचनं मदादिदोषमोचनं प्रलम्बबाहुविक्रमं प्रभो प्रमेयवैभवं निसङ्गचापसायकं धरं त्रिलोकनायकं दिनेशवंशमण्डनं महेशचापखण्डनं मुनीन्द्रचित्तरञ्जनं सुरारिवृन्दभञ्जनं मनोजवैरिवन्दितं यजादिदेवसेवितं विशोधबोधविग्रहं समस्तदूषणापहं नमामि जानकीपतिं सुखाकरं सतां गतिं भजे सशक्तिसानुजं सचीपतिप्रियनुजं त्वदङ्घ्रिसीमये नरा भजन्ति हीनमत्सराः पतन्ति नो भवार्णवे वितर्कवीचिसङ्कुले विविक्तवासिनः सदा भजन्ति मुक्तये मुदा निरसहीन्द्रियादिकं प्रयान्ति ते गतिं स्वकं त्वमेकमद्भुतं प्रभुं निरीहमीश्वरं विभुं जगद्गुरुं च शाश्वतं तुरीयमेव केवलं भजामि भाववल्लभं सुयोगिनां सुदुर्लभं स्वभक्तकल्पपादपं समस्तसेव्यमन्वहम् अनूपरूपभूपतिं नतोऽहमुर्विजापतिं प्रसीद मे नमामि ते पदाब्जभक्तिदेहि मे पठन्ति ये स्तवं त्विदं सदादरेण ते पदं व्रजन्ति नात्र संशयं त्वदीयभक्तिसंयुताः। इति श्रीरामचन्द्र स्तुतिः। श्रीरामचन्द्र स्तुतिः। नमामि भक्तवत्सलं कृपालुशीलकोमलं भजामि ते पदाम्बुजं ह्यकामिनां स्वधामदो निकामश्यामसुन्दरं भवाम्भुवार्धिमन्दरं प्रफुल्लकञ्जलोचनं मदादिदोषमोचनं प्रलम्बबाहुविक्रमं प्रभो प्रमेयवैभवं निसङ्गचापसायकं धरं त्रिलोकनायकं दिनेशवंशमण्डनं महेशचापखण्डनं मुनीन्द्रचित्तरञ्जनं सुरारिवृन्दभञ्जनं मनोजवैरिवन्दितं यजादिदेवसेवितं विशोधबोधविग्रहं समस्तदूषणापहं नमामि जानकीपतिं सुखाकरं सतां गतिं भजे सशक्तिसानुजं सचीपतिप्रियनुजं त्वदङ्घ्रिसीमये नरा भजन्ति हीनमत्सराः पतन्ति नो भवार्णवे वितर्कवीचिसङ्कुले विविक्तवासिनः सदा भजन्ति मुक्तये मुदा निरसहीन्द्रियादिकं प्रयान्ति ते गतिं स्वकं त्वमेकमद्भुतं प्रभुं निरीहमीश्वरं विभुं जगद्गुरुं च शाश्वतं तुरीयमेव केवलं भजामि भाववल्लभं सुयोगिनां सुदुर्लभं स्वभक्तकल्पपादपं समस्तसेव्यमन्वहम् अनूपरूपभूपतिं नतोऽहमुर्विजापतिं प्रसीद मे नमामि ते पदाब्जभक्तिदेहि मे पठन्ति ये स्तवं त्विदं सदादरेण ते पदं व्रजन्ति नात्र संशयं त्वदीयभक्तिसंयुताः। इति श्रीरामचन्द्र स्तुतिः। श्रीरामचन्द्र स्तुतिः। नमामि भक्तवत्सलं कृपालुशीलकोमलं भजामि ते पदाम्बुजं ह्यकामिनां स्वधामदो निकामश्यामसुन्दरं भवाम्भुवार्धिमन्दरं प्रफुल्लकञ्जलोचनं मदादिदोषमोचनं प्रलम्बबाहुविक्रमं प्रभो प्रमेयवैभवं निसङ्गचापसायकं धरं त्रिलोकनायकं दिनेशवंशमण्डनं महेशचापखण्डनं मुनीन्द्रचित्तरञ्जनं सुरारिवृन्दभञ्जनं मनोजवैरिवन्दितं यजादिदेवसेवितं विशोधबोधविग्रहं समस्तदूषणापहं नमामि जानकीपतिं सुखाकरं सतां गतिं भजे सशक्तिसानुजं सचीपतिप्रियनुजं त्वदङ्घ्रिसीमये नरा भजन्ति हीनमत्सराः पतन्ति नो भवार्णवे वितर्कवीचिसङ्कुले विविक्तवासिनः सदा भजन्ति मुक्तये मुदा निरसहीन्द्रियादिकं प्रयान्ति ते गतिं स्वकं त्वमेकमद्भुतं प्रभुं निरीहमीश्वरं विभुं जगद्गुरुं च शाश्वतं तुरीयमेव केवलं भजामि भाववल्लभं सुयोगिनां सुदुर्लभं स्वभक्तकल्पपादपं समस्तसेव्यमन्वहम् अनूपरूपभूपतिं नतोऽहमुर्विजापतिं प्रसीद मे नमामि ते पदाब्जभक्तिदेहि मे पठन्ति ये स्तवं त्विदं सदादरेण ते पदं व्रजन्ति नात्र संशयं त्वदीयभक्तिसंयुताः। इति श्रीरामचन्द्र स्तुतिः। श्रीरामचन्द्र स्तुतिः। नमामि भक्तवत्सलं कृपालुशीलकोमलं भजामि ते पदाम्बुजं ह्यकामिनां स्वधामदं निकामश्यामसुन्दरं भवाम्भुवार्धिमन्दरं प्रफुल्लकञ्जलोचनं मदादिदोषमोचनं प्रलम्बबाहुविक्रमं प्रभो प्रमेयवैभवं निसङ्गचापसायकं धरं त्रिलोकनायकं दिनेशवंशमण्डनं महेशचापखण्डनं मुनीन्द्रचित्तरञ्जनं सुरारिवृन्दभञ्जनं मनोजवैरिवन्दितं यजादिदेवसेवितं विशोधबोधविग्रहं समस्तदूषणापहं नमामि जानकीपतिं सुखाकरं सतां गतिं भजे सशक्तिसानुजं सचीपतिप्रियनुजं त्वदङ्घ्रिसीमये नरा भजन्ति हीनमत्सराः पतन्ति नो भवार्णवे वितर्कवीचिसङ्कुले विविक्तवासिनः सदा भजन्ति मुक्तये मुदा निरसहीन्द्रियादिकं प्रयान्ति ते गतिं स्वकं त्वमेकमद्भुतं प्रभुं निरीहमीश्वरं विभुं जगद्गुरुं च शाश्वतं तुरीयमेव केवलं भजामि भाववल्लभं सुयोगिनां सुदुर्लभं स्वभक्तकल्पपादपं समस्तसेव्यमन्वहम् अनूपरूपभूपतिं नतोऽहमुर्विजापतिं प्रसीद मे नमामि ते पदाब्जभक्तिदेहि मे पठन्ति ये स्तवं त्विदं सदादरेण ते पदं व्रजन्ति नात्र संशयं त्वदीयभक्तिसंयुताः। इति श्रीरामचन्द्र स्तुतिः। श्रीरामचन्द्र स्तुतिः। नमामि भक्तवत्सलं कृपालुशीलकोमलं भजामि ते पदाम्बुजं ह्यकामिनां स्वधामदं निकामश्यामसुन्दरं भवाम्भुवार्धिमन्दरं प्रफुल्लकञ्जलोचनं मदादिदोषमोचनं प्रलम्बबाहुविक्रमं प्रभो प्रमेयवैभवं। निसङ्गचापसायकं धरं त्रिलोकनायकं दिनेशवंशमण्डनं महेशचापखण्डनं मुनीन्द्रचित्तरञ्जनं सुरारिवृन्दभञ्जनं मनोजवैरिवन्दितं यजादिदेवसेवितं विशोधबोधविग्रहं समस्तदूषणापहं नमामि जानकीपतिं सुखाकरं सतां गतिं भजे सशक्तिसानुजं सचीपतिप्रियनुजं त्वदङ्घ्रिसीमये नरा भजन्ति हीनमत्सराः पतन्ति नो भवार्णवे वितर्कवीचिसङ्कुले विविक्तवासिनः सदा भजन्ति मुक्तये मुदा निरसहीन्द्रियादिकं प्रयान्ति ते गतिं स्वकं त्वमेकमद्भुतं प्रभुं निरीहमीश्वरं विभुं जगद्गुरुं च शाश्वतं तुरीयमेव केवलं भजामि भाववल्लभं सुयोगिनां सुदुर्लभं स्वभक्तकल्पपादपं समस्तसेव्यमन्वहम् अनूपरूपभूपतिं नतोऽहमुर्विजापतिं प्रसीद मे नमामि ते पदाब्जभक्ति देहि मे पठन्ति ये स्तवं त्विदं सदादरेण ते पदं व्रजन्ति नात्र संशयं त्वदीयभक्तिसंयुताः। इति श्रीरामचन्द्र स्तुतिः। श्रीरामचन्द्र स्तुतिः। नमामि भक्तवत्सलं कृपालुशीलकोमलं भजामि ते पदाम्बुजं ह्यकामिनां स्वधामदं निकामश्यामसुन्दरं भवाम्भुवार्धिमन्दरं प्रफुल्लकञ्जलोचनं मदादिदोषमोचनं प्रलम्बबाहुविक्रमं प्रभो प्रमेयवैभवं निसङ्गचापसायकं धरं त्रिलोकनायकं दिनेशवंशमण्डनं महेशचापखण्डनं मुनीन्द्रचित्तरञ्जनं सुरारिवृन्दभञ्जनं मनोजवैरिवन्दितं यजादिदेवसेवितं विशोधबोधविग्रहं समस्तदूषणापहं नमामि जानकीपतिं सुखाकरं सतां गतिं भजे सशक्तिसानुजं सचीपतिप्रियनुजं त्वदङ्घ्रिसीमये नरा भजन्ति हीनमत्सराः पतन्ति नो भवार्णवे वितर्कवीचिसङ्कुले विविक्तवासिनः सदा भजन्ति मुक्तये मुदा निरसहीन्द्रियादिकं प्रयान्ति ते गतिं स्वकं त्वमेकमद्भुतं प्रभुं निरीहमीश्वरं विभुं जगद्गुरुं च शाश्वतं तुरीयमेव केवलं भजामि भाववल्लभं सुयोगिनां सुदुर्लभं स्वभक्तकल्पपादपं समस्तसेव्यमन्वहम् अनूपरूपभूपतिं नतोऽहमुर्विजापतिं प्रसीद मे नमामि ते पदाब्जभक्ति देहि मे पठन्ति ये स्तवं त्विदं सदादरेण ते पदं व्रजन्ति नात्र संशयं त्वदीयभक्तिसंयुताः। इति श्रीरामचन्द्र स्तुतिः। श्रीरामचन्द्र स्तुतिः। नमामि भक्तवत्सलं कृपालुशीलकोमलं भजामि ते पदाम्बुजं ह्यकामिनां स्वधामदं निकामश्यामसुन्दरं भवाम्भुवार्धिमन्दरं प्रफुल्लकञ्जलोचनं मदादिदोषमोचनं प्रलम्बबाहुविक्रमं प्रभो प्रमेयवैभवं निसङ्गचापसायकं धरं त्रिलोकनायकं दिनेशवंशमण्डनं महेशचापखण्डनं। मुनीन्द्रचित्तरञ्जनं सुरारिवृन्दभञ्जनं मनोजवैरिवन्दितं यजादिदेव सेवितं विशोधबोधविग्रहं समस्तदूषणापहं नमामि जानकीपतिं सुखाकरं सतां गतिं भजे सशक्तिसानुजं सचीपतिप्रियनुजं। त्वदङ्घ्रिसीमये नरा भजन्ति हीनमत्सराः पतन्ति नो भवार्णवे वितर्कवीचिसङ्कुले विविक्तवासिना सदा भजन्ति मुक्तये मुदा निरसहीन्द्रियादिकं प्रयान्ति ते गतिं स्वकम्। त्वमेकमाद्भुतं प्रभुं निरीहमीश्वरं विभुं जगद्गुरुं च शाश्वतं तुरीयमेव केवलं भजामि भाववल्लभं सुयोगिनां सुदुर्लभं स्वभक्तकल्पपादपं समस्तसेव्यमन्वहम्। अनूपरूपभूपतिं नतोऽहमुर्विजापतिं प्रसीद मे नमामि ते पदाब्जभक्ति देहि मे। पठन्ति ये स्तवं त्विदं सदादरेण ते पदं व्रजन्ति नात्र संशयं त्वदीयभक्तिसंयुताः। इति श्रीरामचन्द्र स्तुतिः। श्रीरामचन्द्र स्तुतिः। नमामि भक्तवत्सलं कृपालुशीलकोमलं भजामि ते पदाम्बुजं ह्यकामिनां स्वधामदं निकामश्यामसुन्दरं भवाम्भुवार्धिमन्दरं प्रफुल्लकञ्जलोचनं मदादिदोषमोचनं प्रलम्बबाहुविक्रमं प्रभो प्रमेयवैभवं निसङ्गचापसायकं धरं त्रिलोकनायकं दिनेशवंशमण्डनं महेशचापखण्डनं मुनीन्द्रचित्तरञ्जनं सुरारिवृन्दभञ्जनं मनोजवैरिवन्दितं यजादिदेव सेवितं विशोधबोधविग्रहं समस्तदूषणापहं नमामि जानकीपतिं सुखाकरं सतां गतिं भजे सशक्तिसानुजं सचीपतिप्रियनुजं। त्वदङ्घ्रिसीमये नरा भजन्ति हीनमत्सराः पतन्ति नो भवार्णवे वितर्कवीचिसङ्कुले विविक्तवासिना सदा भजन्ति मुक्तये मुदा निरसहीन्द्रियादिकं प्रयान्ति ते गतिं स्वकम्। त्वमेकमाद्भुतं प्रभुं निरीहमीश्वरं विभुं जगद्गुरुं च शाश्वतं तुरीयमेव केवलं भजामि भाववल्लभं सुयोगिनां सुदुर्लभं स्वभक्तकल्पपादपं समस्तसेव्यमन्वहम्। अनूपरूपभूपतिं नतोऽहमुर्विजापतिं प्रसीद मे नमामि ते पदाब्जभक्ति देहि मे। पठन्ति ये स्तवं त्विदं सदादरेण ते पदं व्रजन्ति नात्र संशयं त्वदीयभक्तिसंयुताः। इति श्रीरामचन्द्र स्तुतिः। श्रीरामचन्द्र स्तुतिः। नमामि भक्तवत्सलं कृपालुशीलकोमलं भजामि ते पदाम्बुजं ह्यकामिनां स्वधामदं निकामश्यामसुन्दरं भवाम्भुवार्धिमन्दरं प्रफुल्लकञ्जलोचनं मदादिदोषमोचनं प्रलम्बबाहुविक्रमं प्रभो प्रमेयवैभवं निसङ्गचापसायकं धरं त्रिलोकनायकं दिनेशवंशमण्डनं महेशचापखण्डनं मुनीन्द्रचित्तरञ्जनं सुरारिवृन्दभञ्जनं मनोजवैरिवन्दितं यजादिदेव सेवितं। विशोधबोधविग्रहं समस्तदूषणापहं नमामि जानकीपतिं सुखाकरं सतां गतिं भजे सशक्तिसानुजं शचीपतिप्रियनुजं। त्वदङ्घ्रिसीमये नरा भजन्ति हीनमत्सराः पतन्ति नो भवार्णवे वितर्कवीचिसङ्कुले विविक्तवासिना सदा भजन्ति मुक्तये मुदा निरसहीन्द्रियादिकं प्रयान्ति ते गतिं स्वकम्। त्वमेकमाद्भुतं प्रभुं निरीहमीश्वरं विभुं जगद्गुरुं च शाश्वतं तुरीयमेव केवलं भजामि भाववल्लभं सुयोगिनां सुदुर्लभं स्वभक्तकल्पपादपं समस्तसेव्यमन्वहम्। अनूपरूपभूपतिं नतोऽहमुर्विजापतिं प्रसीद मे नमामि ते पदाब्जभक्ति देहि मे। पठन्ति ये स्तवं त्विदं सदादरेण ते पदं व्रजन्ति नात्र संशयं त्वदीयभक्तिसंयुताः। इति श्री रामचंद्र स्तुतिः। पूरा वीडियो देखने के लिए धन्यवाद। यदि चैनल में नए हैं तो चैनल को सब्सक्राइब अवश्य करें, साथ ही बेल आइकन प्रेस करें एवं कमेंट बॉक्स में अपनी राय अवश्य दें। मिलते हैं अगली वीडियो में, तब तक के लिए जय श्री कृष्ण, जय श्री राधे।